ओम हिरण्यपात्रं मधोः पूर्णं दधाति मधव्योसानेति एकदा ब्रह्मणोपहरति एकदैव यजमान आयुस्तेजो दधाति ओम नीराजनं समानीतं कर्पूरेण समन्वितं तुभ्यं दशाम्यां देवी गृह्यातं सुरपूजिते कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि। ओम श्री जगन्मात्रे नमः। नीराजनान्ते शुद्ध आचमनीयं समर्पयामि। कर्पूर महामंगल नीराजन दीपं दर्शयामि। ఇచ్చేసి మీరు అక్షతలు తీసుకోండి. ఓం ఓం तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इति मंत्रपुष्पांजलिं समर्पयामि। इंको अक्षतలు తీసుకోండి. ఓం ప్రదక్షిణ ఓం यानि